अस्तु। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वे काव्यकुतूहलिनः। मेघदूतकाव्यस्य प्रथमं श्लोकं ह्यः वयं परिशीलितवन्तः। शापेन अस्तङ्गमितमहिमा कश्चन यक्षः भूलोकमागत्य रामगिरौ आश्रमेषु निवासं कृतवान् इति ज्ञातवन्तः। ततः अधिकं विवरणम् अनुक्त्वा द्वितीयं श्लोकम् इदानीं गच्छामः। अनन्तरं द्वितीयः श्लोकः अस्ति। तस्मिन्नद्रौ कतिचिदबला विप्रयुक्तः सकामी नीत्वा मासान् कनकवलयभ्रंशरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं वप्रक्रीडा परिणतगजप्रेक्षणीयं ददर्श इति द्वितीयः श्लोकः अस्ति। पदविभागं कुर्मः। तस्मिन् अद्रौ कतिचित् अबला विप्रयुक्तः सः कामी नीत्वा मासान् कनकवलयभ्रंशरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघम् आश्लिष्टसानुं वप्रक्रीडा परिणतगजप्रेक्षणीयं ददर्श। एवं पदविभागः अस्ति। तस्मिन् अद्रौ पूर्वतने श्लोके उक्तमस्ति सः यक्षः रामगिरौ आश्रमेषु वसतिं कृतवान् इति। तस्मिन् अद्रौ इत्युक्ते अद्रिः पर्वतः, अद्रौ पर्वते, रामगिरौ। वस्तुतः रामगिरिः अपि चित्रकूटपर्वतः यः अस्ति तस्य एव एकम् अङ्गम्। अतः तस्मिन् चित्रकूटपर्वते तस्मिन् अद्रौ सः कामी, एषः यक्षः यः कान्तया विरहितः अस्ति, तामेव चिन्तयन् अस्ति, सः कामी अस्ति। सः यक्षः कामी कतिचित् मासान् नीतवान् अस्ति। केचन मासाः कथमपि अतिवाहिताः तेन। कतिचित् मासान् नीतवान् अस्ति। कतिचित् नाम कति मासान् नीतवान् अस्ति इति यदि पृच्छ्यते, उत्तरत्र श्लोकस्य पठनेन अस्माभिः ज्ञायते सः 8 मासान् यापितवान् अस्ति। 8 मासाः इदानीं गताः सन्ति। नीत्वा मासान् कतिचित्, कतिचित् मासान् नीत्वा, नीत्वा नाम यापयित्वा, कतिचित् मासान् नीत्वा सः कामी यक्षः। तस्य एकं सुन्दरं विशेषणं दत्तमस्ति कालिदासेन। कनकवलयभ्रंशरिक्तप्रकोष्ठः अबला विप्रयुक्तः सः कामी। अबलया स्त्रियोषिदबला प्रियसी, प्रिया इत्यर्थे। तया सह विप्रयुक्तः,
विरहितः अस्ति, अबला विप्रयुक्तः अस्ति, सः कामी, सः इदानीं कीदृशः जातः अस्ति इति चेत् नितरां कृशः जातः अस्ति। कृशः जातः अस्ति इति कालिदासः न वदति। सः कथमस्ति इति चेत् कनकवलयभ्रंशरिक्तप्रकोष्ठः। यक्षः देवयोनिः, एते सर्वेपि यक्षाः, विद्याधराः, किन्नराः, किंपुरुषाः, ते सर्वेपि वैभवेन जीवनं कुर्वन्ति, आभूषणादिकं बहु धरन्ति, सोऽपि वलयादिकं धरति स्म। वलयः नाम कंकणं, कंकणं धरति स्म सः। किन्तु इदानीं विरह कारणतः सः एतावान् कृशः जातः अस्ति। तेन धृतः कनकवलयः, सुवर्णस्य कंकणं यदस्ति कनकवलयः, सः इदानीं हस्तात् भ्रष्टः अस्ति। प्रकोष्ठः इति एकः शब्दः प्रयुक्तः अस्ति। सामान्यतः वयं संभाषण शिबिर परंपरायां ये पठनं कृतवन्तः स्मः, वयं सामान्यतः एकस्य शब्दस्य एकम् अर्थं जानीमः। वयं प्रकोष्ठ शब्दं सामान्यतः रूम इत्यर्थे, कमरा इत्यर्थे वयं प्रयुञ्ज्महे वस्तुतः, किन्तु तस्य शब्दस्य अन्योपि अर्थः अस्ति। प्रकोष्ठः नाम कूर्परतः मणिबन्धपर्यन्तः भागः। कूर्परतः मणिबन्धपर्यन्तः यः भागः अस्ति सः भागः प्रकोष्ठः इति कथ्यते। प्रकोष्ठे सः कनकवलयं धृतवान् आसीत्। प्रकोष्ठात् इदानीं कनकवलयः प्रभ्रष्टः अस्ति। अतः सः प्रकोष्ठः इदानीं रिक्तः जातः अस्ति। अतः सः कनकवलयभ्रंशरिक्तप्रकोष्ठः जातः अस्ति। तात्पर्यं किमस्ति इति चेत् सः तथा कृशः जातः अस्ति यत् तेन धृतम् आभरणं, त्रापि सुवर्णकङ्कणं यदस्ति तद् हस्तात् प्रकोष्ठात् प्रभ्रष्टमस्ति। अतः अबलाविप्रयुक्तः कनकवलयभ्रंशरिक्तप्रकोष्ठः सः कामी तस्मिन् अद्रौ कतिचित् मासान् नीत्वा, कतिचित् द्वितीया विभक्ति अत्र, कतिचित् मासान् नीत्वा अनन्तरं सः आषाढस्य प्रथम दिवसे, आषाढमासः सन्निहितः अभवत्। आषाढमासस्य प्रथमं दिनं प्रतिपत्तिथिः, तस्मिन् दिने आषाढमासस्य प्रथम दिवसे सः एकं मेघं ददर्श। कुत्र मेघं दृष्टवान् इति चेत् आश्लिष्टसानुं। यः मेघः सानुम् आश्लिष्टवान् अस्ति, सानुः नाम पर्वतस्य शिखरप्रदेशः, पर्वतशिखरम् आश्लिष्टवन्तम् आलिङ्गितवन्तम्, तन्नाम पर्वतशिखरे स्थितवन्तं तादृशम् आश्लिष्टसानुं मेघं सः ददर्श, दृष्टवान्। स च मेघः कीदृशः अस्ति? किं सुन्दरं विशेषणम् अत्र अस्ति। वप्रक्रीडा परिणत गज प्रेक्षणीयं मेघं ददर्श। स च मेघः अत्यन्तं प्रेक्षणीयः, दर्शनयोग्यः अस्ति, सुन्दरः अस्ति। कः इव दर्शनीयः अस्ति इति चेत् वप्रक्रीडा परिणत गजः इव प्रेक्षणीयः। वस्तुतः गजः एव प्रेक्षणीयः। गजस्य दर्शनं कस्य वा सन्तोषं न जनयति। अहं 5 वर्षेभ्यः पूर्वम् अमेरिकां गतवान् आसम्। तत्र कदाचित् एतस्य श्लोकस्य पाठनप्रसङ्गः आगतः।
मध्ये उक्तवान् गजस्य दर्शनम् इत्युक्ते बालानां नितरां कुतूहलकरम् इत्युक्तवान्। बालानां गजस्य दर्शने महत् औत्सुक्यं भवति इति। ज्येष्ठाः उक्तवन्तः न न बालानां केवलं न अस्माकमपि औत्सुक्यमेव इति। किमर्थम् इदं स्मृतवान् इति चेत् गजः एव प्रेक्षणीयः सर्वेषां दृष्ट्या। गजः एव प्रेक्षणीयः। तत्रापि एषः गजः वप्रक्रीडापरिणतः गजः अस्ति। वप्रक्रीडा शब्दस्य अर्थः नाम शृङ्गाभ्यां मृत्तिकायाः राशिः अस्ति, ततः मृत्तिकायाः उत्खातं कुर्वन्ति। कदाचित् वृषभाः अपि तत् कार्यं कुर्वन्ति, तथैव गजाः अपि कुर्वन्ति। शृङ्गादिभिः मृत्तिकादीनाम् उत्खातकेलिः सा केली अस्ति। तस्यां क्रीडायां वप्रक्रीडायां यः कश्चन परिणतः अस्ति, एक्स्पर्ट् अस्ति, अतः सः कथं प्रेक्षणीयः भवति। गजः तादृशीं क्रीडां कुर्वन् भवति चेत् दन्ताभ्यां सह मृत्तिकाम् उत्खाय उत्खाय क्षिपति चेत् तं परितः सर्वत्रापि मृत्तिका प्रसृता भवति। प्रायः इदानीमपि गजः एषः मेघः अस्ति। मेघः यत्र अस्ति ततः तस्य मेघस्य केचन भागाः इतस्ततः विकीर्णाः इव जायन्ते। तस्मात् कारणात् एव वप्रक्रीडायां परिणतः गजः यथा प्रेक्षणीयः भवति, तद्वत् एषः मेघः अपि प्रेक्षणीयः अस्ति। अतः वप्रक्रीडा परिणत गज प्रेक्षणीयं तादृशं मेघम् एषः यक्षः दृष्टवान्। तर्हि तात्पर्यं तस्मिन् पर्वत प्रदेशे कान्तया विरहितः सः यक्षः नितरां कृशः सन् कतिचित् मासान् कष्टेन नीत्वा अनन्तरम् आषाढमासस्य प्रथमदिवसे पर्वतशिखरम् आश्लिष्टवन्तं वप्रक्रीडा परिणत गजः इव यः प्रेक्षणीयः अस्ति, तादृशम् एकं मेघं दृष्टवान् इति अस्य द्वितीयस्य श्लोकस्य अर्थः। ततः अग्रे तृतीयं श्लोकं वयं पश्यामः। तस्य स्थित्वा कथमपि पुरः कौतुकाधानहेतोः अन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनोऽप्यन्यथा वृत्तिचेतः कंठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे। तस्य स्थित्वा कथमपि पुरः कौतुकाधान हेतोः अंतर्बाष्पः चिरम् अनुचरः राजराजस्य दध्यौ मेघालोके भवति सुखिनः अपि अन्यथा वृत्ति चेतः कंठाश्लेष प्रणयिनि जने किं पुनः दूरसंस्थे इति पदविभागः। पूर्वतन श्लोके उक्तमस्ति सः यक्षः कञ्चित् मेघं ददर्श। मेघं दृष्टवान् सः। तदनन्तरञ्च तस्य स्थित्वा कथमपि पुरः यथा कथमपि तस्य मेघस्य पुरतः सः स्थितवान्। कथमपि नाम मेघस्य दर्शनेन विरहिणां विरहबाधा अत्यन्तं भवति इति कविसमयः। अतः यद्यपि तस्य महान् क्लेशः अभवत्, तर्हि अपि कथमपि तस्य पुरतः स्थित्वा कथमपि पुरः पुरतः एव पुरः
कौतुकाधान हेतु सह कौतुकम् आदधाति विस्मयं जनयति तादृशस्य तस्य पुरतः स्थित्वा कौतुकाधान हेतोः तस्य मेघस्य पुरतः स्थित्वा सः अंतर्बाष्पः तस्य यक्षस्य नेत्राभ्यां बाष्पं निर्गन्तुम् उद्युक्तम् अभवत् किन्तु बहिः नागतम् अंतर्बाष्पः सोढवानित्यर्थः अंतर्बाष्पः सः चिरं दध्यौ दीर्घकालपर्यन्तं सः तथैव स्थित्वा ध्यानं कृतवान् नाम ध्यै चिन्तायाम् इति धातुः चिन्तयामास चिन्तां कृतवान् कः यक्षः यक्षः इत्यस्य निमित्तम् अत्र शब्दः प्रयुक्तः अस्ति राजराजस्य अनुचरः राजराजः इति कुबेरवाचकः अन्यः शब्दः राजराजो धनाधिपः इति अमरः अतः कुबेरवाचकः अन्यः शब्दः राजराजः इति राजराजस्य अनुचरः कुबेरस्य सेवकः एषः यक्षः अंतर्बाष्पः सन् किंचित् अधिककालमेव चिरं यावत् सः तथैव दध्यौ चिन्तां कुर्वन् सः तत्र स्थितवान् किमर्थं तथा स्थितवान् इति चेत् अग्रे वदति मेघालोके भवति सुखिनोऽपि चेतः अन्यथा वृत्ति मेघालोकः भवति चेत् मेघस्य दर्शनं भवति चेत् आलोकः दर्शनं मेघस्य दर्शनं भवति चेत् यः मनुष्यः सुखी अस्ति तादृशस्य जनस्यापि सुखिनः अपि जनस्य यः सुखी जनः अस्ति तादृशस्य जनस्यापि चेतः अन्यथा वृत्ति भवति सर्वदा यथा प्रकृतिस्थं भवति चेतः तथा न विकारं प्राप्नोति मेघस्य दर्शनं भवति चेत् यस्य कस्यापि जीविनः चित्तं यदस्ति मनः यदस्ति तत् विकारं प्राप्नोति मेघालोके सुखिनः अपि जनस्य चित्तम् अथवा चेतः मनः यदस्ति तत् अन्यथा वृत्ति भवति नाम विकारं प्राप्नोति सुखी जनः अस्ति चेत् तादृशस्य तन्मध्ये कंठाश्लेष प्रणयिनि जने दूर संस्थे किं पुनः प्रणयी जनः अस्ति अत्यन्तं प्रियकरः जनः अस्ति तत्रापि कीदृशः प्रणयी इति चेत् कंठाश्लेष प्रणयी जनः कंठे आश्लेषः करणीयः आलिङ्गनं करणीयं तादृशः जनः अत्यन्तं प्रीतिमान् जनः इत्यर्थः कंठाश्लेष प्रणयी जनः तादृशे जने दूरसंस्थे दूरे तिष्ठति सति कंठाश्लेष प्रणयिनि जने दूरसंस्थे किं पुनः किं वक्तव्यम् यः जनः सुखी अस्ति तस्य कंठाश्लेष प्रणयी जनः अपि पार्श्वे एव अस्ति तादृशस्यापि जनस्य मेघस्य दर्शनेन मनसि कश्चन विकारः भवति इत्यस्ति चेत् यस्य कंठाश्लेष प्रणयी जनः दूरे तिष्ठति तादृशस्य जनस्य विषये पुनः किं वक्तव्यम् इति तर्हि तात्पर्यं कौतुकाधान हेतोः तस्य पुरः कथमपि स्थित्वा राजराजस्य अनुचरः एषः अंतर्बाष्पः सन् चिरं दीर्घकालं यावत् दध्यौ नाम चिन्तां कृतवान् इत्यर्थः अनन्तरं मेघालोके सुखिनः अपि चेतः अन्यथा वृत्ति भवति एवं सति कंठाश्लेष प्रणयिनि जने
दूर संस्थे किं पुनः इति अन्वयः अस्य श्लोकस्य अयमर्थः। तृतीयं श्लोकं पश्यामः। श्लोकत्रयम् अद्य समापयामः। तृतीयः श्लोकः अस्ति। प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिम् सप्रत्यग्रैः कुटजकुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार। प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं सः प्रत्यग्रैः कुटजकुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार इति पदविभागः। मेघं दृष्टवान् सः, मेघं दृष्ट्वा सः प्रेयसीं स्मृतवान् सः। मेघस्य दर्शनेन तस्य मनसि स्मरणं तथा अभवत्। स यथा कथमपि महता कष्टेन मेघस्य पुरतः स्थितवान् अस्ति। सः तस्य स्थित्वा कथमपि पुरः इति पूर्वम् उक्तमस्ति। सः चिन्तयन् अस्ति, इदानीमत्र रामगिरौ इदानीम् आषाढमासः अस्ति, मेघः इदानीम् अत्र आगतः अस्ति, मम गृहं तु अस्ति अलकानगर्यां, हिमालये अस्ति सः। इत्युक्ते अत्र इदानीम् आषाढमासः आगतः अस्ति, मेघः आगतः अस्ति। इतः अनन्तरं मेघः अग्रे अग्रे गत्वा सः कदाचित् अलकानगरपर्यन्तमपि गच्छति। मेघस्य दर्शनं यदा भवति, मम स्थितिरेव एवमस्ति, मम प्रियतमायाः कीदृशी स्थितिः भवेत्। मेघस्य दर्शनं भवति चेत् विरहिणीनां स्थितिः अत्यन्तं शोचनीया भवति। न्यूनातिन्यूनं सा अहं जीवामि इति एतां वार्तां वा यदि शृणुयात् तर्हि किञ्चित् धैर्यं सा धरेत्। अत्र आगमनानन्तरम् एतेषु 8 मासेषु मया पत्नीं प्रति कदापि पत्रं न लिखितं, वार्ता न प्रेषिता एव अस्ति। अतः इदानीं न्यूनातिन्यूनम् अहं कुशली अस्मि इति वार्तां प्रेषयामि चेत् सा निश्चयेन जीवितम् अवलम्बते, प्राणान् धारयिष्यति। सा धैर्येण प्राणान् धारयिष्यति। प्राणधारणं कर्तुं वा तस्याः मम कुशलमयी वार्ता अपेक्षिता भवति। तदर्थम् अहमिदानीं वार्तां प्रेषयितुम् इच्छामि। इदानीमेव किमर्थम् इति चेत् प्रत्यासन्ने नभसि, नभस् शब्दः प्रयुक्तः अस्ति। वयमर्थं जानीमः, नभः नाम आकाशः इति एकः अर्थः अस्ति एव। अन्योपि अर्थः अस्ति नभस् शब्दस्य, श्रावणमासः इत्यर्थः। श्रावणमासे प्रत्यासन्ने सति। कथम् एतत्? आषाढस्य प्रथमदिवसे इति वदन् अस्ति, पुनः श्रावणमासे प्रत्यासन्ने इति कथम् इति चेत् मेघः इदानीम् अत्र अस्ति रामगिरौ मध्यभारते। इतः स क्रमशः सञ्चारं कुर्वन् शनैः शनैः अन्ततो गत्वा अलकापर्यन्तं यदा गच्छति, तावति काले तत्र श्रावणमासः सन्निहितः भवति। अतः प्रत्यासन्ने नभसि, श्रावणे संप्राप्ते सति, श्रावणमासानन्तरं वृष्टिः भविष्यति। श्रावणमासे संप्राप्ते सति
दयितायाः जीवितालम्बनार्थी तदनन्तरं मम दयिताया अस्ति तस्याः जीवितस्य आलम्बनम् अपेक्षितम्। तच्च आलम्बनं कथं प्राप्यते इति चेत् अहं कुशली अस्मि इति वार्तां प्राप्नोति चेत् सा निश्चयेन जीवितम् आलम्बते। तस्मात् कारणात् नभसि प्रत्यासन्ने सति श्रावणमासे सन्निहिते सति दयिता जीवितालम्बनार्थी दयितायाः प्रेयस्याः जीवितविषये आलम्बनार्थी अयं यक्षः जीमूतेन मेघेन मेघशब्दस्य मेघविषये अन्यः शब्दः प्रयुक्तः अस्ति जीमूतः। जी शब्दस्य जीवनं जलम् इत्यर्थः। जलस्य मूतः मूतः नाम स्यूतः इति कथ्यते। अतः जीमूतः मेघेन स्वकुशलमयीं प्रवृत्तिं हारयिष्यन् सः स्वस्य प्रवृत्तिं हारयितुम् इच्छति। वार्ता प्रवृत्तिर्वृत्तान्तः इति अमरकोशः। प्रवृत्तिः नाम वार्ता इत्यर्थः। स्वकुशलमयीं प्रवृत्तिं हारयिष्यन् यस्यां वार्तायां स्वस्य कुशलविषयः अस्ति कुशलमयी वार्ता तां वार्तां हारयिष्यन् प्रापयिष्यन् प्रापयितुम् इच्छन् इति तात्पर्यम्। जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं तर्हि वार्तां नयतु इति सः वक्तव्यः। कथं तेन सह परिचयः सम्पादनीयः? तदर्थं सः किं कृतवान् इति चेत् सप्रत्यग्रैः कुटजकुसुमैः कल्पितार्घाय तस्मै तस्य अर्घं कर्तुं सः इष्टवान्। अर्घः नाम पूजाविधिः। पूजां सः कथं कृतवान् इति चेत् सप्रत्यग्रैः कुटजकुसुमैः कुटजकुसुमानि गिरिमल्लिका पुष्पाणि यानि च पुष्पाणि पर्वते स्वयमेव वर्धन्ते तानि पुष्पाणि कुटजकुसुमानि गिरिमल्लिका पुष्पाणि। अतः तानि च पुष्पाणि कथं सन्ति इति चेत् प्रत्यग्राणि अत्यन्तं फ्रेश। अतः सा प्रत्यग्रैः कुटजकुसुमैः तस्मै अर्घं कल्पितवान्। यस्मै एवं अर्घं कल्पितमस्ति तस्मै कल्पितार्घाय तस्मै अर्घ इत्यस्य पूजाविधिः इत्यर्थः। कुटजकुसुमैः यस्य अर्घः कल्पितः अस्ति तादृशाय स्वागतं व्याजहार। सः प्रथमं तस्य स्वागतं करोति। अर्घं दत्वा अनन्तरं सः स्वागतं करोति। कीदृशैः वचनैः इति चेत् प्रीति प्रमुख वचनं स्वागतं व्याजहार। प्रीतिपूर्वकं वचनं यस्य श्रवणेन निश्चयेन अस्य साहाय्यं कर्तुं सन्देशं स्वीकृत्य अहं गच्छेयमेव इति सः मनसि निर्णयं कुर्यात्। तथा प्रीत्या वक्तव्यं। यं कञ्चित् जनमुद्दिश्य किमपि कार्यं वदामः चेत् आदेशं कुर्मः चेत् सर्वे कुर्वन्ति इति नास्ति। स्वामी भृत्यभावः अस्ति चेत् कदाचित् भृत्याः कुर्युः। अन्यथा अन्येषां द्वारा कार्यं कारणीयं चेत् प्रीतिप्रमुखवचनानि वक्तव्यानि। तस्मात् कारणात् एषः यक्षः प्रीतिप्रमुखवचनं स्वागतं। प्रीतिपूर्वकवचनं यत्र अस्ति तादृशं स्वागतम् एषः व्याजहार उक्तवान्। कीदृशः सन् इति चेत् प्रीतः सन्। स्वयमपि प्रीतः अस्ति। दयितां प्रति वार्तां प्रेषयितुं कश्चन मेसेंजर लब्धः अस्ति इति तस्य महान् सन्तोषः अभवत्। तस्मात् कारणात् स्वयं च प्रीतः सन् प्रीतिप्रमुखवचनं स्वागतं सः तस्मै व्याजहार। अस्य श्लोकस्य तर्हि अन्वयः नभसि प्रत्यासन्ने सति दयिता जीवितालम्बनार्थी सः यक्षः जीमूतेन स्वकुशलमयीं प्रवृत्तिं हारयिष्यन्
प्रत्यग्रैः कुटज कुसुमैः कल्पितार्घाय तस्मै प्रीति प्रमुख वचनम स्वागतम व्याजहारः व्याजहार प्रीतः इत्यपि यक्षस्यैव विशेषणम्। एवं सः मेघं दृष्ट्वा तद्वारा वार्तां प्रेषयामि इति निश्चयं कृत्वा प्रथमं तस्य स्वागतं व्याजहार। एतावदुक्त्वा अद्यतनं